प्रणम्यशिरसा देवं गौरीपुत्रं विनायकम् भक्तार्या स्मरे नित्यम् आयुष्कामार्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजभक्तं चतुर्दकं लम्बोदरं पञ्चमञ्च च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमन्तु विनायकम् एकादशं गणपतिम् द्वादशन्तु गजाननम् द्वादशैतानि नामानि त्रिसन्दयः पटेन्नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं परम् विद्यार्थिलभते विद्याम् धनार्तिलभते धनम् पुत्रार्तिलभते पुत्रान् मोक्षार्तिलभते गतिं जपेत् गणपतिस्तोत्रं फलम् लभेत् संवत्सरेण सिद्धं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वाय समर्पयेत् तस्य विद्या भवतेत् पर्वा गणेशस्य प्रसादतः